श्रीयमुना कवचं मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा। सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णा नेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः। सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। दशोत्तरशतं नित्यं त्रिमासावधि भक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयमुना कवचं सम्पूर्णम्। यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा। सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णा नेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी
चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधि भक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् श्रीयमुनाकवचं सम्पूर्णम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधि भक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय
पठेत्परमादभूतम् दशोत्तरशतं सर्वतीर्थफलं लभेत् अन्ते व्रजेत्परं धाम गोलोकं योगिदुर्लभम् श्रीयमुनाकवचं सम्पूर्णम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसाकन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधि भक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी
चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुनामे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते
यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी
चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरीरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् षडूराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामाभ्रुभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवासांस सम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमस्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तुरम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापापहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते
यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयमुनाकवचं सम्पूर्णम्।